सर्वेभ्यो नमो नमः। मम नाम रश्मिता नायक। अहं केन्द्रीय संस्कृत विश्वविद्यालय श्री रणवीर परिसरस्य शिक्षाशास्त्री द्वितीयवर्षस्य छात्राधिपति अस्मि। अद्य मम बिन्दवः शारीरिकशिक्षाया लक्ष्यम् उद्देश्यं महत्त्वं च। आधुनिकसमाजे शारीरिकशिक्षायाः महत्त्वम् अत्यधिकं वर्तते। केवलं बौद्धिकविकासः न अपि तु शारीरिक मानसिक सामाजिक विकासः अपि अस्ति। शारीरिकशिक्षा एतत् सर्वं साधयति। अस्याः माध्यमेन विद्यार्थिनः स्वास्थ्यं सक्रियः च भवन्ति। शारीरिकशिक्षा केवलं क्रीडानां शिक्षणं न अपि तु जीवनशैली निर्माणे एव महत्त्वपूर्णभागः सन्ति। एषः मनुष्यस्य सर्वाङ्गीणविकासे प्रमुखः भूमिकाः निर्वहन्ति। तदनन्तरं शारीरिकशिक्षायाः लक्ष्यं। शारीरिकशिक्षायाः लक्ष्यं मुख्यलक्ष्यं स्वास्थ्यशरीरस्य निर्माणः अस्ति। स्वास्थ्यशरीरे स्वास्थ्यमनः इति सिद्धान्तः अस्य आधारः अस्ति। अस्य माध्यमेन शारीरिकसुदृढता वर्धते, स्नायवः सशक्ताः भवन्ति, शरीरस्य लचीलता फ्लेक्सिबिलिटी वर्धते, शरीरस्य सम्यक् विकासः भवति। अतः शारीरिकशिक्षायाः लक्ष्यं केवलं शरीरस्य वर्धनं न अपि तु स्वस्थजीवनस्य निर्माणः अस्ति। तदनन्तरं शारीरिकशिक्षायाः महत्त्वं। शारीरिकशिक्षायाः महत्त्वं जीवनस्य प्रत्येकस्मिन् क्षेत्रे दृश्यते। प्रथमतः स्वास्थ्यरक्षणं क्षेत्रे नियमितव्यायामेन शरीरं निरोगः भवति। निरोगाणां सम्भावना न्यूनता भवति। द्वितीयतः मानसिकशान्तिक्षेत्रे क्रीडानां व्यायामैश्च मानसिकतनावः न्यूनः भवति। मनः प्रसन्नः भवति। अनुशासनः। तृतीयतः अनुशासनः शारीरिकशिक्षायाः न्यूनपालनं शिक्षयति। समयपालनस्य महत्त्वं वर्धयति। चतुर्थतः सहयोगभावना। क्रीडायाः समूहकार्यं भवति। अतः सहयोगभावना वर्धते। आत्मविश्वासः वर्धते। क्रीडासु सफलता आत्मविश्वासं वर्धयति। रोगप्रतिरोधकशक्तिः। नियमितव्यायामेन शरीरस्य रोगप्रतिरोधकशक्तिः वर्धते। अतः स्पष्टं यत् शरीरस्य शिक्षा केवलं क्रीडा न अपि तु जीवनस्य आधारः अस्ति। शारीरिकशिक्षायाः उद्देश्यं। शारीरिकशिक्षायाः अनेकानि उद्देश्यानि सन्ति। शारीरिकविकासः, कौशलिकविकासः, स्वस्थजीवनकौशलनिर्माणं, नैतिकमूल्यविकासः, क्रीडाभावनाः विकासः, सामाजिकविकासः इति।